अथ श्रीमद्भागवत महापुराणं द्वादशस्कन्धे नवमोऽध्यायः। सुत उवाच संस्तुतो भगवान्नित्थं मार्कण्डेयेन धीमता नारायणो नरसखप्रीता भृगोद्वहम्। श्रीभगवानुवाच भो भो ब्रह्मर्षिं वर्यासे सिद्ध आत्मसमाधिना मयि भक्त्यानपायिन्य तपस्वाध्याय संयमये वयं ते परितुष्टा स्म त्वद्बृहद् व्रतचर्यया वरं प्रतीक्षा भद्रं ते वरदिशा दभीप्सितं। श्रीशिरुवाच जितं ते देवदेवेश प्रपन्नार्थे हराच्युत वरेणैता बतालं नो यद् भवान् समदृश्यत गृहीत्वा जादयो यस्य श्रीमत्पादाब्जदर्शनं मनसा योगपक्वेन स भवान् मेक्षयुग्मेक्षगोचरः अथाप्यम्बुजपत्राक्ष पुण्यश्लोकशिखामणि द्रक्षे मायं ययालोक सपालो वेदसद्भिदाम्। सुत उवाच इतीडितोर्चित काममृषीण भगवान् मुनि तथेति स्मयन् प्रागाद् बदर्याश्रममीश्वरः तमेव चिन्तयन्नर्थमृषि स्वाश्रम एव च वसन्नग्न्यर्कं सुमम्भु भूवायो वियदात्मसु ध्यायन् सर्वत्र च हरिं भावद्रव्यैरपूजयत् क्वचित् पूजां विसस्मार प्रेम प्रसरसम्प्लुतः तस्यैकदा भृगु श्रेष्ठ पुष्पभद्रा तटे मुनिः उपासीनस्यां सन्ध्यायां ब्रह्मन् वायुरवोन्महान् तं चण्डशब्दं समुदीरयन्तं बलाका अन्वभवन् करालाः अक्षस्तभिष्टा मुमुचुस्तडिद्भिः स्वानन्द उच्चैरविवर्षधाराः ततो व्यदृश्यन्त चतुसमुद्रा समन्ततस्मा तलमाग्रसन्तः समीरविगुर्मिभिरुग्रनक्र महाभयावर्त गभीरघोषाः अन्तर्बहिस्ताद्विरतिद्युतिखरै शतहृदा रूपतापितं जगत् चतुर्विधं वीक्ष सहात्मना मुनिर्जलाप्लुतां क्ष्मां विमनासमत्रसत् तस्यैवमुद्वीक्षत उर्मिभीषण प्रवञ्जना घूर्णितवार्म हार्णवान् आपूर्यमाणो वरसद्भिरम्बुदै क्ष्मामप्यधाद् द्वीपवर्षाद्रिभिः समम् सक्ष्मान्तरिक्षं सदिवं सभागणं त्रैलोक्यमासीत् सह दिग्भिराप्लुतं स एकविभुर्वरितो महामुनिर्बभ्राम विक्षेप्य जटाजडान्धवत् सूत्रेट्परितो मकरैस्तिमिङ्गिलै रूपधृतो बीचिन भास्वता हतः तमस्य पारे पतितो भ्रमन् दिशो न वेदखं गां च परिश्रमेशितः क्वचित् गतो महावर्ते तरलैस्ताडिता क्वचित् यादोभिर्भक्षति क्वापि स्वयमन्योन्यघातिभिः क्वचिच्छोकं क्वचिन्मोहं
क्वचिद् दुःखं सुखं भयं क्वचिन्मृत्युमवाप्नोति व्याध्यादि विरुतार्दितः आयुतायुतवर्षाणां सहस्राणि शतानि च व्यतिर्यो भ्रमतस्तस्मिन् विष्णुमायावृतात्मनः स कदाचिद् भ्रमं तस्मिन् प्रेतेभ्यः ककुदे द्विजा न्यग्रोधपूतं ददृशे फलपल्लवशोभितं प्रागुत्तरस्यां शाखायां तस्यावेददृशे शिशुं शयानं पर्णपुटके ग्रसन्तं प्रभयातमः महामरकतश्यामं श्रीमद्वदनपङ्कजं कम्बोग्रीवं मौरस्कं सुनासं सुन्दरभ्रुवं श्वासे जदलकाभातं कम्बुश्रीकर्णदाडिमं विद्रुमधरभाषेशच्छोणयितसुधास्मितं पद्मगर्भारुणापाङ्गं हृद्यासवलोकनं श्वासे जद्बले संविघ्न निगमनविदलोदरम् चार्वाङ्गुलिभ्यां पाणिभ्यमुन्नीय चरणाम्बुजं मुखे निधाय विप्रेन्द्रो धयन्तं वीक्ष्य तद्दर्शनाद् वितपरिश्रमो मुदा परिश्रमो मुदा प्रोत्फुल्लरित पद्मविलोचनाम्बुजः प्रहृष्टरोमाद्भुतभावसङ्कितः प्रष्टुं तुरस्तं प्रससार बालकं तावत् शिशोर्वै श्वसितेन भार्गव सुन्तशरीरं मशको यथा विशात् तत्राप्यदून्यस्तमचष्टकृत्स्नसो यथा पुरा मुह्यं दतीव विस्मितः खम्रुदसेव गणनद्रिसागरान् खम्रुदशिवगणनद्रिसागरान् द्वीपान् सवर्षान् ककुभसुरासुरान् वनानि देशान् सरिता पुराकरान् खेटान् व्रजानाश्रम वर्णवृत्तयः महान्ति भूतान्यथ भौतिकान्यसौ कालं च नानायुगकल्पकल्पनं यत् किञ्चिदन्याद् व्यवहारकारणं ददर्श विश्वं सदिभावभासितं हिमालयं पुष्पवहां सतां नदीं निजाश्रमं तत्र ऋषि न पश्यात् विश्वं विपश्यन्स्व वसितात्सि सोर्भे बहिर्निरस्तो न्यपतल्लयाब्धौ तस्मिन् पृथिव्या चकुदे प्ररूढं वटं च तत्पर्णपुटे शयानं तोकं च तत्प्रेमसुधास्मितेन निरीक्षितोऽपाङ्गनिरीक्षणेन तथा तं बालकं वीक्ष्य नेत्राभ्यां धिष्ठितं हृदि अभ्ययादतिं संक्लिष्टपरिष्वक्तो मधुक्षजं तावत् स भगवान् साक्षात् योगाधीशो गुहाशय अन्तर्दध ऋषे सद्यो यथेह निशनिर्मिता तमन्वथ बटो ब्रह्मन् सलीलं लोकसम्प्लवादितिरोधाय क्षणादस्य स्वाश्रमे पुरवत् स्थितः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तदशस्कन्धे मायादर्शनं नाम नवमोत्सवः। श्रीकृष्ण गोविन्द हरे मुरारे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति।
अथ दशमोऽध्यायः। सुत उवाच सैव मनुभो येदं नारायण विनिर्मितं वैभवं योगमायायास्तमेव शरणं ययौ। मार्कण्डेय उवाच प्रपन्नोऽस्म्यङ्घ्रि मूलं ते प्रपन्ना भयदं हरि यन्माया या विबुधा मुह्यन्ते ज्ञानकाशया। सुत उवाच तमेवं निभृतात्मानं वृषेण देवी पर्यटन् रुद्राण्या भगवान् रुद्रो ददर्श स्वगणैर्वृतः। अथोमा तं ऋषिं वेक्ष्य गिरीशं समभाषत पश्येमं भगवान् विप्रं निवृतात्मेन्द्रियाशयं निवृतोदञ्जसव्रातं वातापाये यथार्णवम् कुर्वास्य तपसा साक्षात् संसिद्धिं सिद्धिदो भवान्। श्री भगवान् वाच नैवेच्छत्याशिष क्वापि ब्रह्मर्षिर्मोक्षमप्युत भक्तिं परां भगवते लब्धवान् पुरुषेभ्यै अथापि संवदिष्यामो भवान्येतेन साधूनाम् अयं हि परमो लाभो नृणां साधु समागमः। सुत उवाच इत्युक्त्वा तमुपेयाय भगवान् स सतां गति ईशान सर्वविद्यानामीश्वर सर्वदेहिनां तयोरागमनं साक्षाद्दिशयोर्जगदात्मनु न वेद रुद्धते वृत्तेरात्मानं विश्वमेव च। भगवांस्तद्विज्ञाय गिरीशो योगमायया आवेशत्तद् गुहाकाशं वायुश्छिद्रमिवेश्वर आत्मन्यपि शिवं प्राप्तं ताडितपिङ्गजटाधरं त्रक्षं दशभुजं प्रांशुमुद्यन्तमिव भास्करम् व्याघ्रचर्माम्बरधरं शूलखट्वाङ्गचर्मभि अक्षमालाडमरुका कपालासीधनुषः बिभ्राणं सभातं विचक्षरिति विस्मितं किमिदं कुत एवेदे समाधेर्विरतो मुनिः नेत्रे उन्मील्य ददृशे सागाणं सोमया गतं रुद्रं त्रिलोकैकगुरुं ननाम शिरसा मुनिः तस्मै सपर्यां व्यदधात् सगणाय सौमया स्वागतासनं पाद्यार्घ्य गन्धस्त्रगधूपदीपकै आह चात्मानुभावेन पूर्णकामस्य ते विभो करवामं किमीशान येनेदं निर्वृतं जगत् नमः शिवाय शान्ताय सत्त्वाय प्रमृडाय च रजोजुषे प्यघोराय नमस्तुभ्यं तमोजुषे। सुत उवाच एवं स्तुत स भगवानादि देव सतां गति परितुष्ट प्रसन्नात्मा प्रहसंस्तमभासत। श्री भगवान् वाच वरं व्रीणीष्व न कामं वरदिशा वयं त्रयः अमोघं दर्शनं येषां मृत्यु यद् विन्दते मृतं ब्रह्मण साधव शान्ता निसङ्गा भूतवत्सला एकान्तभक्ता स्मासु निर्वैरा समदर्शिनः सलोकालोकपालास्तान् वन्दन्त्यार्पन्तुपासते। अहं च भगवान् ब्रह्मा स्वयं च हरिरीश्वरः न ते मय्यच्युते जे च भिदामढ्वपि
चक्षते नात्मनश्च जनस्यापि तद्युष्मन्दयमीमहि न यमायानि तीर्थानि न दिवा चेतनोज्जिता न चेतनोज्जिता ते पुनन्त्युरुकालेन यूयं दर्शनमात्रतः ब्राह्मणेभ्यो नमस्यामो ये स्मद्रूपं त्रयीमयम् बिभ्रात्यात्मसमाधान तपस्वाध्याय संयमयी श्रवणाद दर्शनाद वापि महापातकिनोऽपि वः शुद्ध्यैरन्नान्त्यजाश्चापि किमु सम्भाषणादिवि श्रुतवाचैते चन्द्रललामस्य धर्मगुह्योपबृंहितं वचोमृतायन मृषेर्नात्रेप्यदकर्णयोऽपि वन् सचेरं मायया विष्णुर्भ्रामितकर्षितो भृशं शिवभागमृतध्वस्तक्लेशपुञ्जस्तमब्रवीत् ऋषिर्वाच अहो ईश्वरलीलेयं दुर्वे भाव्या शरीरिणां यन्नमन्ति चितव्यानि स्तुवन्ते जगदीश्वराः धर्मं ग्राहयितुं प्राय प्रवक्तारस्य देहिनाम् आचरन्त्यनुमोदन्ते क्रियमाणं स्तुवन्ति च नैतावता भगवत स्वमायामयवृत्तिभिः न दोषेतानुभावस्तेर्मायेन कुहकं यथा दृष्ट्वेदं मनसा विश्वमात्मनानुप्रवेश्य गुणे कुर्वद्भिराभाति कर्तेव स्वप्नदृग् यथा तस्मै नमो भगवते त्रिगुणाय गुणात्मने केवलायाद्वितीयाय गुरवे ब्रह्ममूर्तये कम्ब्रिडेनु परं भूमन्वरं त्वद् वरदर्शनात् यद्दर्शनात् पूर्णकाम सत्यकामः पुमान् भवेत् वरमेकं दृढेथापि पूर्णात् कामाभिवर्षणात् भगवत्यच्युतां भक्तिं तत्परेषु तथा त्वयि श्रुतवाच इत्यर्चितो भेष्टुं तस्य मुनिना सूक्तया गिरा तमाह भगवन् सर्वया चाभिनन्दितः कामो महर्षि सर्वोऽयं भक्तिमां त्वमधो क्षजे आकल्पान्तादयस पुण्यमजराम रता तथा ज्ञानं त्रैकालिकं ब्रह्मन् विज्ञानं च विरक्तिमात् ब्रह्मवर्चस्विनो भूयात् पुराणाचार्य तास्तु ते श्रुतोवाच एवं वरान् स मुनये दत्त्वा गात्र्यक्ष ईश्वरः देव्यै तत्कर्म कथयन्ननुभूतं पुरा मुना सोऽप्यवाप्तमायोगमहिमा भार्गवोत्तमः विचरत्यधुनाप्यद्धाहारावि कान्ततां गतः अनुवर्णितमेतत्ते मार्कण्डेयस्य धीमतः अनुभूतं भगवतो माया वैभवमद्भुतम् एतत् केचिद विद्वांसो माया संस्कृति माध्वनः अनाद्यावर्तितं दृढं कदाचित् कं प्रचक्षति य एवमेतद् भृगुवर्यवर्णितं रथाङ्गपाणेरनुभावितं संश्रावयेद् संशृणुयाद् बुभो तयोर्न कर्मा सय संस्कृतिर्भवेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे दशमोत्सवः। श्रीकृष्ण गोविन्द हरे मुरारे नाथ नारायण वासुदेव आनन्द वैकुण्ठ मुकुन्द कृष्ण
गोविन्द दामोदर माधवेति